प्रियदर्शकाः विनम्रम् अभिवादनम्। अहमस्मि ऋचा। अहं चास्मि ज्योतिः। ऋचे, अद्य कैः विशिष्टगुणैः समलङ्कृता अस्माकं वार्तावली इति सूचयतु। सूचयामि। अद्य दर्शकानाम् आमोदनाय विशिष्टैका पञ्चतन्त्रीया रोचककथा प्रस्तूयते। तथा च नहि त्वं मां विस्मारयितुं क्षमसे इत्यस्मिन् अद्य अस्ति प्रथम भारतीय चलचित्रस्य निर्माता सुविख्यातः दादा साहब फाल्के। चलचित्रजगतः सर्वोत्कृष्टः पुरस्कारो हि यस्य नाम्ना प्रदीयते। ऋचे, अत्रैव सर्वं सूचयिष्यति किम्? अलमति विस्तरेण। वार्तावल्याः आरम्भे सुमधुरसुभाषितस्य अस्माकं परम्परा नैव त्यक्तव्या। तथैव नहि त्यक्तव्याः अस्माभिः जीवने कदापि केचन गुणाः। एहि अवलोकयन्तु गुणान् तान् सुभाषितमाध्यमेन। षट् गुणाः पुरुषेणेह त्यक्तव्या न कदाचन। सत्यं दानमनालस्यम् अनसूया क्षमा धृतिः। सदा सत्य बोलना, खुले हृदय से दान करना, आलस्य और ईर्ष्या भाव से दूर रहना तथा क्षमा और दृढ़ता से युक्त होना, मनुष्य को ये 6 गुण कभी नहीं छोड़ने चाहिए। A person should always follow the 6 qualities of truthfulness, generosity, tolerance and firmness, staying away from jealousy and sloth. सत्यं। षड्गुणैः एतैः समलङ्कृतं जीवनमेव वस्तुतः सुजीवनम्। दर्शकाः जीवनमार्गे एव सन्ततं जायमानाः विविध देशान्तरीय घटनाः अवलोकयन्तु। प्रधानमन्त्रिणा नरेन्द्र मोदिना उत्तरप्रदेशस्य बलिया जनपदे उज्ज्वला योजना समारब्धा। योजनान्तर्गतं 5,000 कोटि संख्याकेभ्यः निर्धनपरिवारेभ्यः निःशुल्क महानसीय वातिव्यवस्था समनुष्ठास्यते। एतस्यानन्तरं वाराणस्यां प्रधानमन्त्रिणा सौरोर्जया सञ्चालितानाम् 11 वैद्युतनौकानां समवायोऽपि समुद्घाटितः। ततश्च सांस्कृतिकाध्ययनकेन्द्र ज्ञानप्रवाहं सम्प्राप्य तेन तत्रस्थसङ्ग्रहालये सांस्कृतिकरिक्थानां दर्शनमप्यकारी। मध्यप्रदेशस्य उज्जयिन्यां समायोज्यमाने सिंहस्थकुम्भमेलके झञ्झावातेन सह प्रचण्डवृष्टिवशात् 7 जनाः कालकवलिताः, 3,100 च आहताः संसूच्यन्ते। राज्यप्रशासनेन मृतकानां परिजनेभ्यः 7 लक्ष रूप्यकाणां गभीरतया व्रणितेभ्यश्च 50,000 रूप्यकाणां साहाय्यराशिः उद्घुष्टः। केन्द्रप्रशासनेन उत्तराखण्ड विधानसभायां दलसदस्यीय शक्तिपरीक्षणाय उच्चतमन्यायालयीयः परामर्शः सम्मतः। इदं शक्तिपरीक्षणम् आगामि 10 दिनाङ्के भविता। प्रक्रियायाः अस्याः दृश्याङ्कनाभिलेखनं विधास्यते, यत्र काङ्ग्रेसदलात् असन्तुष्टाः नवसङ्ख्याकाः विरोधिविधानसभासदस्याः उपस्थित्यै अनर्हाः घोषिताः। राष्ट्रपतिभवने समायोजिते 63 संख्याके राष्ट्रिय चलचित्र पुरस्कार समारोहे राष्ट्रपति प्रणव मुखर्जिना प्रसिद्धाय चलचित्राभिनेत्रे मनोज कुमाराय दादा साहेब फाल्के पुरस्कारः प्रदत्तः। अत्रावसरे एव संस्कृत चलचित्र निर्देशकः विनोद मंकारा रजतकमल पुरस्कारेण सम्मानितः। उत्तराखण्डे शताधिकप्रहलमितक्षेत्रे भीषण दावानलः दुरापन्नः। दावानलं शमयितुं राष्ट्रीय राज्यीयापत्प्रतीकारबल सैन्यारक्ष्यग्निशमनसेवादलैः सफलतया भृशं प्रयतितम्। ध्येयमिदं यत् एतेन दावानलेन महती हानिः समुपकल्प्यते। अशेषे हि देशे भीषणातपः प्रकोपः दरीदृश्यते। उत्तरप्रदेश, बिहार, पञ्जाब, राजस्थान, हिमाचल प्रदेश, हरियाणादिराज्येषु जनजीवनम् एतेन दुष्प्रभावितम्। नैकेषु स्थलेषु तापमानाङ्कः वरीवर्धते। भीषणातपद्वारा तु सम्प्रति शिमलायामपि विषमा स्थितिः। अगुस्ता वेस्टलैंड उदग्र विमान प्रवञ्चना प्रकरणे व्यवसायिना गौतम खेतानेन गेरोसा हैश्के इत्याभ्याम् उत्कोचग्रहण विषयः स्वीकृतः। पूर्व वायुसैन्य प्रमुखात् एसपी त्यागिना सहापि प्रवर्तन निदेशालयेन परिपृच्छा व्यधायि। संसदीय कार्यमन्त्री वेंकैया नायडुः समसूचयत् यत् प्रकरणेऽस्मिन् नैकोऽपि दोषी सहिष्यते।
अन्ताराष्ट्रिय मुद्राकोषेण एतत् सत्रमुद्दिश्य भारतस्य आर्थिकविकासः 7.5% यावत् स्थातुं समाकलितः। एतत् संस्थानुसारेण ईन्धनमूल्यापचित्या भारतस्य आर्थिकस्थितिः समेधमाना इति प्रख्यापितम्। तुर्कीदेशस्य प्रधानमन्त्रिणा अहमद दावूदोगलू वर्येण स्वीयपदपरित्यागः समुद्घुष्टः। साम्प्रतिक राजनीतिपरिदृश्ये देशस्य राष्ट्रपतेः इतोपि प्राबल्यं समनुष्ठितुम् एतस्य समुद्घोषणेयं परिभाव्यते। साम्प्रतम् आगामि 22 दिनाङ्के नूतनप्रधानमन्त्रिणः निर्वाचनं समनुष्ठास्यते। ऋचे यदि अवधानेन पश्यामः तर्हि जीवनस्य प्रत्येकं प्रभागे गणितस्य एव प्रभावः दरीदृश्यते। परं न जाने कथं गणितमिति श्रुत्वा जनाः पलायन्ते। सत्यं ज्योतिः, अहमपि एवं मन्ये। अस्तु, त्वमेव वद, 75 संख्यायाः 75 संख्यया सह किं तावत् गुणनफलं? सूचयामि। इयान् विलम्बः? अस्य तु उत्तरमस्ति 25,600,500 इति। जानासि, अत्र मया वैदिकगणितसूत्रं प्रयुक्तम् एकाधिकेन पूर्वेण। अहो, कियत् सारल्येन उक्तवती भवती। दर्शकाः अतीव रोचकमिदं। दर्शकाः वैदिकगणितस्य ईदृशैः एव रोचकतथ्यैः सह मिलामः सुविख्यातं गणितज्ञं जेम्स् ग्लावर् महोदयम्। Today we have with us Mr. James Glover from UK. He has more than 30 years experience in the study and teaching of Vedic mathematics. Namaskar sir. I welcome you to our special Sanskrit program Partavali. Thank you. Mr. Glover, at very first I want to know what attracted you to Vedic mathematics. Well, that was a long time ago. It was in the mid-1970s. And the famous book, Vedic Mathematics, by Shankaracharya Sri Bharati Krishna Tirtha, was published about 10 years previous to that. Okay. And it was through my interest in Advaitic philosophy, through the School of Economic Science based in London, that I first hit upon Vedic mathematics of the Shankaracharya. So I began to study it, and what was very attractive about it was that it is a unifying and a very holistic system. What are the similarities and differences between today's mathematics and Vedic mathematics? All of today's mathematics has sutras behind it. So Vedic mathematics is not exclusive. It is not that there are two systems of mathematics. That is wrong thinking. Yes, Vedic mathematics has some alternative methods of calculation, but that is only one part of what Vedic mathematics is. When you solve a mathematical problem, there is a thinking process going on. Now, by whatever means you do it, there will be a sutra, if you do it this way, another sutra behind your thought process, if you do it that way. It doesn't matter whether you're using one of his methods or you're just using conventional maths. So, for example, Paravarcha Yojayet is one of the sutras. It says transpose and adjust. When you divide a number by a fraction, you flip the second fraction and change the sign to a time sign. Right. This is transpose and adjust. Paravarcha Yojayet. Paravartya Yojayet. Yes. Yeah. Another application is when you move terms from one side of an equation to the other with the inevitable change of sign, transpose and adjust. But also you find the same sutra working in many, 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 many different areas. And what's really fascinating is that these different topics, the underlying thought process is the same, and therefore those different topics become connected, not because they are logically connected, but because they are intuitively connected. Mr. Glover, as it is known that the concept of zero, this is the Indian contribution to the world. Are there any other contributions? Yes, zero is one of the most important, but there are many others.
And the first one is the 9 numbers. 9 numbers, yes, of course. And the whole concept within the 9 numbers. You see, numbers are made of these 9 and the 0. There are only 9 numbers and the 0. Yeah. Bigger numbers are made up of these. Each of these 9 numbers is a single entity. Yeah. It is a unity. And one perspective is that there is 1, Yeah, 1. 2 is another 1, 3 is another 1, Yeah. and so on. So the big contribution of India is the 0 and the 9 numbers. Numbers. And then the place value system, which is a brilliant invention Yeah. because it enables us to do calculations. The place value system of hundreds, tens, units, decimal point, and so on. There are many other contributions of Indian mathematics which are not, which are potential contributions. They're not well known about. As? For example, there is a huge amount of mathematics untapped in Sanskrit from the Kerala School of Mathematics. And some of the work at the Sanskrit faculty of the IIT in Mumbai, is working on this to release some of the knowledge that is there. But it is also well known that the classical Indian mathematics dealt with or discovered, I don't know what the right word is, areas of mathematics such as trigonometry, elementary calculus, the so-called Pythagoras' theorem, the so-called Pascal's triangle, the binomial theorem, many areas. I hope through your example, many will get motivated to take up the Vedic mathematics. Thank you very much, sir. Thank you. ऋचे, यदि सर्वेषां कृते वैदिकगणितस्य मार्गः प्रशस्ती भवेत् तर्हि सर्वे एव सरलरीत्या कठिनगणितप्रश्नान् झटिति समाधातुं सक्षमाः स्युः। ज्योतिः एवमेव जीवनस्य कठिनप्रश्नानां सरलसहजरीत्या समाधानं कुर्वन्ति मनोरञ्जकपात्रसमन्विताः पञ्चतन्त्रकथाः। एहि अवलोकयामः श्रवणानन्दयुतां शिक्षणपरां कथाम् एकाम्। नमो नमः देवगणपूतायां ऋषिगणसाधितायां संस्कृतभाषायां निहितस्य नैतिक-व्यावहारिक-बोधप्रदकथासाहित्यस्य उपयोगं विधाय सामान्यप्रजानां रञ्जनात्मकप्रबोधनं हि पुराकालादेव भारते प्रचलितमस्ति। इयमेव बोधनपरम्परा नानाविधमनोरञ्जनपूर्णसञ्चारमाध्यमसङ्कुले यन्त्रसुखप्रधाने मिथस्पर्धमाने आधुनिकेऽस्मिन् युगेऽपि कथाकथनशैल्यामेव विकासम् आप्नुयात् इति विचार्य एव प्रस्तूयते अद्यतनी चित्रग्रीवहिरण्यककथा। अस्ति गोदावरीतीरे साल्मली तरुः। तत्र नानादिग्देशाद् आगत्य रात्रौ पक्षिणो निवसन्ति। अथ कदाचिद् अवसन्नायां रात्रौ लघुपतनकनामा वायसः प्रबुद्धः आयन्तं व्याधम् अपश्यत्। सः तदनुसरणक्रमेण व्याकुलश्चलितः। अथ तेन व्याधेन तण्डुलान् विकीर्य जालं विस्तीर्णम्। सः च प्रच्छन्नो भूत्वा स्थितः। तस्मिन्नेव काले चित्रग्रीवनामा कपोतराजः सपरिवारो विहति विसर्पन् तान् तण्डुलकणान् अपश्यत्। ततः कपोतराजः तण्डुलकणलुब्धान् कपोतान् प्रति आह। कुतो अत्र निर्जने वने तण्डुलकणानां सम्भवः? तन्निरूप्यतां तावत् भद्रमिदं न पश्यामि। तद्वचनं श्रुत्वा कश्चित् कपोतः सदर्पम् आह। आह, किमेवम् उच्यते? वृद्धानां वचनं ग्राह्यम् आपत्काले उपस्थिते सर्वत्रैव विचारे तु भोजनेऽप्यप्रवर्तनम्। एतत् श्रुत्वा सर्वे कपोतास्तत्र उपविष्टाः। अनन्तरं सर्वे जालेन बद्धाः बभूवुः। ततः तस्य वचनात् तत्रावलम्बिताः तं सर्वे तिरस्कुर्वन्ति। तस्य तिरस्कारं श्रुत्वा
चित्रग्रीव उवाच नायम् अस्य दोषः, विपत्काले विस्मयः एव कापुरुषलक्षणं। तदत्र धैर्यमवलम्ब्य प्रतीकारश्चिन्त्यताम्। इदानीम् एवं क्रियताम्, सर्वैः एकचित्ती भूय जालमादाय उड्डीयताम्। इति विचिन्त्य पक्षिणः सर्वे जालमादाय उत्पतिताः। अनन्तरं स व्याधः सुदूरात् जालापहारकान् तान् अवलोक्य पश्चात् धावन् अचिन्तयत्। संहतास्तु हरन्ति मे मम जालं विहङ्गमाः, यदा तु विवदिष्यन्ते वशमेष्यन्ति मे तदा। ततस्तेषु चक्षुर्विषयातिक्रान्तेषु पक्षिषु स व्याधो निवृत्तः। अथ लुब्धकं निवृत्तं दृष्ट्वा कपोतः ऊचु, किमिदानीं कर्तुमुचितम्? अस्माकं मित्रं हिरण्यको नाम मूषकराजो गण्डकी तीरे चित्रवने निवसति। सोऽस्माकं पाशान् छेत्स्यति। इत्यालोच्य सर्वे हिरण्यकविवरसमीपं गताः। ततो हिरण्यकः तद्वचनं प्रत्यभिज्ञाय ससम्भ्रमं बहिर्निसृत्य अब्रवीत्, आह, पुण्यवान् अस्मि, प्रियसुहृन् मे चित्रग्रीवः समायाता। पाशबद्धान् चैतान् दृष्ट्वा सविस्मयः उवाच, सखे, किमेतत्? सखे, अस्माकं लोभस्य फलमेतत्। एतत् श्रुत्वा हिरण्यकः चित्रग्रीवस्य बन्धनं छेत्तुं सत्वरम् उपसर्पति। तेन सर्वेषां बन्धनानि छिन्नानि। ततो सर्वान् सम्पूज्य आह, सखे चित्रग्रीव, सर्वथा अत्र जालबन्धनविधौ दोषमाशङ्क्य आत्मनि अवज्ञा न कर्तव्या। इति प्रबोध्य आतिथ्यं कृत्वा चित्रग्रीवः तेन सम्प्रेषितो यथेष्टदेशान् सपरिवारो ययौ। तर्हि कोऽत्र बोधः भवद्भिरवगतः? निजलोभप्रभाववशात् सुहृदां हितवचनम् अवहेल्य न कदापि विचारविमूढेन भाव्यं, तेन आत्मनाशोऽपि सम्भवति। अथ च कष्टापन्नस्य मित्रस्य सत्वरं साहाय्यं प्रतिपादयन् जनः समाजे शुद्ध्युपास्यो भवति। ज्योतिः सम्प्रति कथायामेव निमग्ना न भवतु। मा विस्मरतु अस्माकम् अग्रिमम् उपप्रभागम्। कथमहं विस्मर्तुं शक्नोमि? अस्य प्रभागस्य नाम एव अस्ति न हि त्वं मां विस्मारयितुं क्षमसे। पुनश्च यस्य कलाकारस्य स्मृति अंशान् अद्य वयं प्रस्तौमः, तं तु सम्पूर्ण चलचित्रजगत् एव विस्मारयितुं न क्षमते। सत्यं, प्रथम भारतीय चलचित्रस्य निर्माता, न केवलं निर्माता, लेखकः, छायांकनकारः, अभिनेता चापि अयमेव आसीत् प्रथमः दादा साहब फाल्के वर्यः। ढुण्डिराज गोविंद फाल्के यो हि दादा साहेब फाल्के नाम्ना जनानां मनस्सु राराज्यते। भारतीय चलचित्र जगतः कृत श्री गणेश पदवीं भजमानः सृजनशील कलाकारश्चासि। अनेन भारतीय पौराणिक कथाधृतानि अविस्मरणीय चलचित्राणि लोकाय अर्पितानि। चलचित्र जगते तस्य समर्पित जीवनं मार्गदर्शनं चावलोक्य भारतीय चलचित्र जगतः सर्वोच्च पुरस्कारोऽपि अस्यैव आख्यापूर्वकं प्रदीयते। परिश्रमपरस्य सृजनशीलस्य चास्य कलाकारस्य कृते मम पार्श्वे तु कलाकाराय ते नमः इत्येव कुसुमाञ्जलिः। भारतीय चलच्चित्र जगतः जनकः दादा साहेब फाल्केः 10+1900 वर्षे लाइफ ऑफ क्राइस्ट इति चलच्चित्र दर्शनानन्तरं भारतीय पौराणिक कथाः आलक्ष्य चलच्चित्र निर्माणाय विचारितवान्। तत्कृते अनुसन्धानं साधन संकलनं च समारब्धवान्। तपसः परिणाम एव यत् 13+1900 मे मासस्य तृतीये दिवसे भारतीय चलच्चित्र जगतः प्रथमं राजा हरिश्चन्द्र इति नामधेयं चलच्चित्रं दर्शकानां नेत्रपथमागतम्। मूकचलच्चित्रयुगे फाल्केः नैकानां सफलचलच्चित्राणां निर्माणमकरोत्।
सत्यपि समाह्वानपूर्णे चलच्चित्रनिर्माणक्षेत्रे दादासाहेब फाल्केः नैराश्यं स्वपराजयञ्च नैवाङ्गीकृतवान्। चलच्चित्रनिर्माणे, निर्देशने अथ च पटकथालेखने यत् पदं तेनोपस्थापितं तमेव पश्चाद्वर्ती चलच्चित्रनिर्मातारः अनुसृतवन्तः। फाल्केः वर्यस्य जन्मशताब्द्यां तत्सम्माने दादासाहेब फाल्के इति पुरस्कारः भारतगणराज्यस्य केन्द्रप्रशासनेन समारब्धः। तदनन्तरं प्रतिवर्षं चलच्चित्रजगति उत्कृष्टयोगदानप्रदात्रे पुरस्कारोऽयं प्रदीयते। भारतीयचलच्चित्रजगते दादासाहेब फाल्केः वर्यस्य योगदानं तु अविस्मरणीयमेव। वयं तु प्रार्थयामः यथा भारतीयचलच्चित्रजगत् प्रतिक्षणं विश्वमानसं वर्धते, तथैव हि चलच्चित्रजगति अमरत्वमापन्नः युगद्रष्टा कलाकारोऽपि अयं सदा सर्वथा च जनमानसे सन्तिष्ठेदिति। वस्तुतः चलच्चित्रजगतः अयमेव नेता प्रणेता सूत्रधारश्च अस्ति। वयम् अस्मदीयान् दर्शकान् पुनः एकवारं स्मारयामः अस्माकं स्पर्धागीतम्। एक लड़की को देखा तो ऐसा लगा जैसे खिलता गुलाब, जैसे शायर का ख्वाब, जैसे उजली किरण, जैसे वन में हिरन, जैसे चांदनी रात, जैसे नगमे की बात, जैसे मंदिर में हो एक जलता दिया। गीतम् एतदपि न कोऽपि विस्मारयितुं क्षमते। 1942 ए लव स्टोरी इत्यस्य चलच्चित्रस्य गीतमेतत् सर्वश्रेष्ठ पार्श्वगायकाय फिल्म फेयर पुरस्कारं, स्क्रीन अवार्ड पुरस्कारं, सर्वश्रेष्ठ गीतकाराय फिल्म फेयर पुरस्कारं चापि अधिगतवत्। अस्य गीतस्य गेयतानुकूलमौलिकानुवादः भवद्भिः आगामी 9 दिनाङ्कं यावत् अस्मभ्यं प्रेषणीयः। निर्णयघोषणा च तदनु मे मासे 14 दिनाङ्के विधास्यते। भवतां गीतानुवादान् पत्राणि च वयम् औत्सुक्येन प्रतीक्षामहे। सम्प्राप्तेषु पत्रेषु च तावत् अशोकः ट्विटर सन्देशद्वारा कथयति, वार्तावली कार्यक्रमः सर्वदा अतीव रुचिकरः भवति। अयं कार्यक्रमः न केवलं संस्कृतज्ञेभ्यः अपि तु सर्वेभ्यः अस्ति। साधुवादाः। निशान्तो ब्रूते, अहं डीडी न्यूज़ वाहिन्याम् उच्चस्तरीयं वार्तावली नाम संस्कृतकार्यक्रमं दृष्ट्वा अतीव आह्लादितः अभवम्। एतदर्थं धन्यवादः सर्वेभ्यः। भूरिशो धन्यवादः महोदय। जगदीशधापि स्वीयोद्गारं प्रकटयन् वदति, अहं प्रतिसप्ताहं वार्तावली कार्यक्रमस्य प्रतीक्षां करोमि। मया सह मम भार्या अपि कार्यक्रमं पश्यति। मम एकं निवेदनमस्ति, वार्तावली मध्ये संस्कृतस्य गीतानां, प्रहेलिकानां, संस्कृतकविपुस्तकपरिचयस्य चोपप्रभागः योजनीयः। दर्शकाः, भवदीयपत्राणि यथार्थतः एव अस्मभ्यं नित्यनूतनप्रेरणाप्रदायिनी सिद्ध्यन्ति। एवमेव आयत्यामपि पत्रकृपा वर्तेत। अधुना च विरमामो वयं भवतां कुशलकामना पूर्वम्। नमस्कारः, शुभं भूयात्।